अरिहन्ताणं नमो सव्व सिद्धाणं नमो सव्व आयरियाणं नमो सव्व उवज्झायाणं नमो लोये सव्व साहूणम्। ॐ ह्रीं सम्यक् दर्शनाय नमः। ॐ ह्रीं सम्यक् ज्ञानाय नमः। ॐ ह्रीं सम्यक् चारित्राय नमः। ॐ नमो अर्हद्भ्यः ईशेभ्यः। ॐ सिद्धेभ्यो नमो नमः। ॐ नमः सर्वसूरिभ्यः उपाध्यायेभ्य ॐ नमः। ॐ नमः सर्वसाधुभ्यः सत्त्वदृष्टिभ्य ॐ नमः। ॐ नमः शुद्धबोधेभ्यश्चारित्रेभ्यो नमो नमः। श्रेयसेस्तु श्रियस्त्वेतादर्हदाद्यष्टकं शुभं स्थानेष्वष्टसुविन्यस्तं पृथग्बीजासमन्वितम्। अद्यं पदं शिरो रक्षेत् परं रक्षतु पालकम्। तृतीयं नयनं रक्षेत् तुर्यं रक्षतु नासिकाम्। पञ्चमं तु मुखं रक्षेत् षष्ठं रक्षतु कण्ठकम्। नाभ्यन्तं सप्तमं रक्षेत् पादान्तां चाष्टमं पुनः। अद्यन्ताक्षरसंलक्षामक्षरं स्थापयत्सितम्। अग्निज्वाला सदृज्ञाना बिन्दुर।